ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ। शन्न इन्द्राग्नी भवतामवो ओभिः इन्द्रावरुणा रातहव्या शमिन्द्रा सोमा आसुविताय संयोः इन्द्रा आपूषणा वाजसातौ शन्नो भगः नः शंसो अस्तु शन्नः पुरन्दिः सन्तु राजाः शन्नः सत्यस्य सुयमस्य शंसः शन्नो अर्यमा पुरुजातो अस्तु शन्नो धाता शमो धत्ता नो अस्तु शन्न उरुचे भवतु स्वधाभिः शं रोदसी बृहते शन्नो अदृश्यन्नो देवानां सुहवानि सन्तो शन्नो अग्निर्ज्योतिरनीको अस्तु शन्नो मित्रावरुणावश्विनाशं शन्नः सुकृतां सुकृतानि सन्तो शन्न इषिरो अभिवातु वाताः शन्नो द्यावा पृथिवी पूर्वहूतौ शमन्तरिक्षं दृशयेनो अस्तु शन्न ओषधेर्वनिनो भवन्तु शन्नो रजसस्पतिरस्तु जिष्णुः शन्न इन्द्रो वसुभिर्देवो अस्तु शमा आदित्येभिर्वरुणः सुशंसाः शन्नो रुद्रो रुद्रेभिर्जला आशश्चन्नस्त्वष्टाग्नाभिरिह शृणोतु शन्नः सोमो भवतु ब्रह्मा शन्नः शन्नो ग्रावाणः शमो सन्तु यज्ञाः शन्नः स्वरोणां मितयो भवन्तु शन्नः त्वस्वा आशं वस्तु वेदेः शन्नः सूर्य उरुचक्षा उदेतु शन्नो भवन्तु प्रदिशश्चतस्रः शन्नः पर्वता ध्रुवयो भवन्तु शन्नः सिन्धवः शमो सन्त्वापाः शन्नो अदितिर्भवतु व्रतेभिः शन्नो भवन्तु मरुतः स्वर्गाः शन्नो विष्णुः शमो पूषानो अस्तु शन्नो भवित्रं शं वस्तु वायुः शन्नो देवः सवेतात्रायामाणः शन्नो भवन्तु शसो विभातेः शन्नः पर्जन्यो भवतु प्रजाभ्यः शन्नः क्षेत्रस्य पतेरस्तु शम्भुः शन्नः सत्यस्य पतयो भवन्तु शन्नो अर्वन्तः शमो सन्तु गावः शन्न ऋभवः सुकृतः सुहस्ताः शन्नो भवन्तु पितरो हवेषु शन्नो देवा विश्वदे एवा भवन्तु शं सरस्वती सह धीभिरस्तु शमभीषा च शमूरातेषा च शन्नो दिव्याः पार्थिवाः शन्नो अप्याः शन्नो अज एकपाद्देवो अस्तु शमहिर्बुद्ध्या आशं समुद्रः शन्नो अपान्नपात्पेरुरस्तु शन्नः पृश्निर्भवतु देवगोपा आदित्या रुद्रावसवो जुषन्तामेदं ब्रह्म क्रियमाणन्नवेयः शृण्वन्तो नो दिव्याः पार्थिवासो गोजाता उत ये यज्ञिया सह ये देवानां ऋत्विजो यज्ञिया सोमनोर्यजत्र अमृता ऋतज्ञाः तेनो रासन्तामुरुगायमद्य यूयं पात स्वस्तिभिः सदा नः तदस्तु मित्रावरुणा तदग्ने संयोरस्मभ्यामिदमस्तु शस्तम् अशीमहि गाधमुत प्रतिष्ठान्नमो दिवे बृहते साधनाय उषा अपस्वसुस्तमः संवर्तयति वर्तनिं सुजातता अयावाजन् देवहितं सनेम मदेम शतहेमा सुवीराः इन्द्रस्य बाहुस्थवीरौरुषाणौ चित्रा इमा वृषभौ पार इष्णो। तौ यो ओक्षे प्रथमो योगा आगते याभ्याञ्जितमसुराणां स्वा आर्यत। आशुष्यशा आनो वृषभो न भीमो घनाघनक्षोभाणश्चर्षणीनां संक्रन्दनो निमेष एकवीरशतं सेना अजयत्साकमिन्द्राः। संक्रन्दनेन निमेषेण जिष्णुना अयोध्येन दुष्यवानेन धृष्णुना तदिन्द्रेण जयता तत्साहध्वञ्युधो नरा इषो हस्तेन वृष्णा। स इषो हस्तैः सनिषङ्गिभिर्वशे संसृष्टा स युधा इन्द्रो गणेन संसृष्टजित्सो मापावा आहुषर्ध्यो उग्रधन्वा प्रतेहिताभिरस्ता। बलविज्ञायस्थवेरः प्रवेरः सहस्वान्वाजे सहमान उग्रः। अभिवेरो अभिषत्वा सहो जिज्जैत्रामिन्द्ररथमातिष्ठ गोविदन्न। इमं वीरमनोहर्षध्वमुग्रमिन्द्रं सखायो अनो संरभध्वम्। ग्रामजितं गोजितं वज्रबाहुं जयन्तमज्मा प्रमृणन्तमोजसा। अभिगोत्राणि सहसा गाहमानोदाय उग्रशतमन्योरिन्द्राः। दुश्च्यवनः प्रतनाषाढयोध्योऽस्माकं सेना अवतो प्रयुत्सो। बृहस्पते परे देया रथेन रक्षोहामित्रान् अपाबाधमानः। प्रभञ्जन् छत्रोन् प्रमृणन्नामित्रानस्माकमेध्यवेता तनूनाम्। इन्द्र एषान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतो सोमाः। देवसेनानामभिभञ्जतेनां जयन्तेनां मरुतो यन्तु मध्ये। इन्द्रस्य वृष्णो वरुणस्य राज्ञा आदित्यानां मरुतां श्रद्धा उग्रं। महामानसां भुवनच्यवानां घोषो देवानां जयतामुदस्थात्। अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तो। अस्माकं वीरा उत्तरे भवन्त्वस्मान् देवासोऽवता हवेषु। इदमुच्छ्रेयो वसनामागां शिवे मेद्या वा पृथिवे अभूताम्। असपत्ना प्रदिशो मे भवन्तो न वै त्वा आद्विष्मो अभयन्नो अस्तु। यता इन्द्राभया आमहे ततो नो अभयं कृधे। मघवञ्छग्धितवत्वन्न ऊतिभिर्विद्विषो विमृधो जहे। इन्द्रं वयमनुराधं हवामहे नो राध्यास्मद्विपदा चतुष्पदा। मानस्येन अररुषेरुपा गुर्विषो ओचेरिन्द्रद्रुहो विनाशया। इन्द्रस्त्रातोत वृत्राः परस्फानो वरेण्यः। स रक्षेता च रमातः स मध्यतः स पश्चात् स पुरस्तान्नो अस्तु। उरुन्नो लोकमनो नेषि विद्वान् स्वा आर्यज्योतिरभयं स्वस्ते। उग्रात इन्द्रास्थवेरस्य बाहो उपाक्षयेमशरणा बृहन्ता। अभयन्नः करत्यन्तरिक्षमभयं द्यावा पृथिवे उभे इमे। अभयं पश्चादभयं पुरस्तादुत्तरादधरादभयन्नो अस्तु। अभयं मित्रादभयमामित्रादभयं ज्ञातादभयं परोक्षात् अभयन्नक्तमभयं दिवा नः सर्वा आशा मम मित्रं भवन्तो। असपत्नं पुरस्तात् पश्चान्नो अभयं कृतं सविता मा दक्षिणत उत्तरान्मा शचीपतिः दिवो मा आदित्या रक्षन्तो भूम्या रक्षन्त्वग्नयः इन्द्राग्नी रक्षतां मा पुरस्तादश्विना आवभितः शर्म यच्छताम् तिरश्चेनघ्न्या रक्षतु जातवेदा भूताकृतो मे सर्वतः सन्तो वर्म। अग्निर्मा आपातो वसुभिः पुरस्तात्तस्मिन् क्रमे तस्मिन् क्षयेतां पुरं प्रैमि समा रक्षतु समा गोपायतु तस्मा आत्मानं परिददे स्वाहा। वायुर्मान्तरिक्षेणैतस्या दिशः पातु तस्मिन् क्रमे तस्मिन् क्षयेतां पुरं प्रैमि समा रक्षतु समा गोपायतु तस्मा आत्मानं परिददे स्वाहा। सोमो मा रुद्रैर्दक्षिणाया दिशः पातु तस्मिन् क्रमे तस्मिन् क्षयेतां पुरं प्रैमि समा रक्षतु समा गोपायतु तस्मा आत्मानं परिददे स्वाहा। वरुणो मादित्यैरेतस्या दिशः पातु तस्मिन् क्रमे तस्मिन् क्षयेतां पुरं प्रैमि समा रक्षतु समा गोपायतु तस्मा आत्मानं परिददे स्वाहा। सूर्यो माद्या वा पृथिवीभ्यां प्रतीच्या दिशः पातु तस्मिन् क्रमे तस्मिन् क्षयेतां पुरं प्रैमि समा रक्षतु समा गोपायतु तस्मा आत्मानं परिददे स्वाहा। आपो मौषाधीमतिरेतस्या दिशः पान्तु तासु क्रमे तासु श्रयेतां पुरं प्रैमि तामा रक्षन्तु तामा गोपायन्तु ताभ्या आत्मानं परिददे स्वाहा। विश्वकर्मा मा सप्तऋषिभिरुदेत्या दिशः पातु तस्मिन् क्रमे तस्मिन् क्षयेतां पुरं प्रैमि समा रक्षतु समा गोपायतु तस्मा आत्मानं परिददे स्वाहा। इन्द्रो मा मरुत्वा आनेतस्या दिशः पातु तस्मिन् क्रमे तस्मिन् क्षयेतां पुरं प्रैमि समा रक्षतु समा गोपायतु तस्मा आत्मानं परिददे स्वाहा। प्रजापतिर्मा प्रजननवान् सह प्रतिष्ठा आया ध्रुवाया दिशः पातु तस्मिन् क्रमे तस्मिन् क्षयेतां पुरं प्रैमि समा रक्षतु समा गोपायतु तस्मा आत्मानं परिददे स्वाहा। बृहस्पतिर्मा विश्वैर्देवैरूर्ध्वाया दिशः पातु तस्मिन् क्रमे तस्मिन् क्षयेतां पुरं प्रैमि समा रक्षतु समा गोपायतु तस्मा आत्मानं परिददे स्वाहा। अग्निं ते वसुवन्तमृच्छन्तो ये मा आघायवः प्राच्या आदिशो भेदासात् वायुन्ते अन्तरिक्षवन्तमृच्छन्तो ये मा आघायव एतस्या आदिशो भेदासात् सोमन्ते रुद्रवन्तमृच्छन्तो ये मा आघायवो दक्षिणाया दिशो भेदासात् वरुणन्ता आदित्यवन्तमृच्छन्तो ये मा आघायव एतस्या दिशो भेदासात्। सूर्यन्ते द्यावापृथिवीवन्तमृच्छन्तो ये मा आघायवः प्रतीच्या आदिशो अभिदासात। अपस्त ओषधीमतिरृच्छन्तो ये मा आघायव एतस्या आदिशो अभिदासात। विश्वकर्माणं ते सप्तर्षिवन्तमृच्छन्तो ये मा आघायव उदेत्यादिशो अभिदासात। इन्द्रन्ते मरुत्वन्तमृच्छन्तो ये मा आघायव एतस्या आदिशो अभिदासात। प्रजापतिन्ते प्रजननवन्तमृच्छन्तो ये मा आघायवो ध्रुवाया आदिशो अभिदासात। बृहस्पतिन्ते विश्वदेववन्तमृच्छन्तो ये मा आघायव ऊर्ध्वाया आदिशो अभिदासात। मित्रः पृथिव्योदक्रामत्तां पुरं प्रणयामि वः। तामावेशता तां प्रवेशता सा वः शर्म च वर्म च यच्छतो। वायुरन्तरिक्षेणोदक्रामत्तां पुरं प्रणयामि वः। तामावेशता तां प्रवेशता सा वः शर्म च वर्म च यच्छतो। सूर्यो दिवोदक्रामत्तां पुरं प्रणयामि वः। तामावेशता तां प्रवेशता सा वः शर्म च वर्म च यच्छतो। चन्द्रमा नक्षत्रैरुदक्रामत्तां पुरं प्रणयामि वः। तामावेशता तां प्रवेशता सा वः शर्म च वर्म च यच्छतो। सोम ओषधीभिरुदक्रामत्तां पुरं प्रणयामि वः। तामाविशता तां प्रविशता सा वः शर्म च वर्म च यच्छतो। यज्ञो दक्षिणाभिरुदक्रामत्तां पुरं प्रणयामि वः। तामाविशता तां प्रविशता सा वः शर्म च वर्म च यच्छतो। समुद्रो नदेभिरुदक्रामत्तां पुरं प्रणयामि वः। तामावेशता तां प्रविशता सा वः शर्म च वर्म च यच्छतो। ब्रह्मा ब्रह्मचारिभिरुदक्रामत्तां पुरं प्रणयामि वः। तामाविशता तां प्रविशता सा वः शर्म च वर्म च यच्छतो। इन्द्रो वीर्येणोदक्रामत्तां पुरं प्रणयामि वः। तामाविशता तां प्रविशता सा वः शर्म च वर्म च यच्छतो। देवा अमृतेनोदक्रामंस्तां पुरं प्रणयामि वः। तामाविशता तां प्रविशता सा वः शर्म च वर्म च यच्छतो। प्रजापतिः प्रजाभिरुदक्रामत्तां पुरं प्रणयामि वः। तामाविशता तां प्रविशता सा वः शर्म च वर्म च यच्छतो। अपन्यदुः पौरुषेयं वधं यमिन्द्राग्नि धाता सवेता बृहस्पतेः। सोमो राजा वरुणो अश्विना आयमः पूषास्मान् परे पातु मृत्योः। यानि चकारा भुवनस्यायस्पतिः प्रजापतिर्मातरिष्वा प्रजाभ्याः। प्रदिशो यानि वसते दिशश्च तानि मे वर्माणि बहुलानि सन्तो। यत्ते एतनुष्वनह्यन्त देवाद्युराजयो देहिनाः। इन्द्रो यच्चक्रे वर्म तदस्मान् पातु विश्वतः। वर्म मेद्या वा पृथिवे वर्म हर्वर्म सूर्याः। वर्म मे विश्वे देवाः क्रन्मा मा प्रापत् प्रतीचिका। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।